कदाचिद् गोपालान् विहितमघसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदम् उद्ध्वंसितुमनाः मघवमदमुद्ध्वंसितुमना विजानन् अपि एतान् विजानन्नप्येतान् विनयमृदु नन्दादिपशुपान् नन्द आदिपशुपान् अभृच्छः कः वा अयं जनक भवताम् उद्यम इति भवतामुद्यम इति। कदाचित् गोपालान् विहितमघसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुद्ध्वंसितुमना विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अभृश्च कोऽयं जनक भवतामुद्यम इति। बभाषे नन्दः त्वां नन्दस्त्वां सुद ननु विधेयः मघवतः विधेयो मघवतो मघो मघः वर्षे वर्षे सुगयति सः वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलम् उपजीव्यं महितले निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः। बभाषे नन्दस्त्वां सुदननु विधेयो मघवतो मघो वर्षे वर्षे सुगयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशव इति। श्रुत्वा वाचं पितुः अयि पितुरयि भवान् आह भवानाह सरसं दिक् एतद् न सत्यं दिगेतत् नो सत्यं मघवजनिता वृष्टिः इति यद् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां मह आरण्ये महारण्ये वृक्षाः किम् इव बलिम् इन्द्राय बलिमिन्द्राय ददते इति। श्रुत्वा वाचं पितुरयि भवानाह सरसं दिगेतन्नो सत्यं मघवजनिता वृष्टिरिति अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षा किमिव बलिमिन्द्राय ददते। इदं तावद् सत्यं तावल् सत्यं यदिह पशवः नः कुलधनं तद् आजीव्याय असौ तदाजीव्यायासौ बलिः अजलभर्त्रे बलिरजलभर्त्रे समुचितः सुरेभ्यः अपि उत्कृष्टाः सुरेभ्योऽपि उत्कृष्टाः ननु धरणिदेवाः क्षितितले ततः ते अपि
आराध्याः ततस्तेऽपि आराध्याः इति जगत् इद त्वं जगत् इद त्वं निज जनान् इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरजलभर्त्रे समुचिता सुरेभ्योऽपि उत्कृष्टा ननु धरणिदेवाक्षिदितले ततस्तेऽपि आराध्या इति जगदिदत्वं निजजनान् भवद्वाजं श्रुत्वा बहुमतियुताः ते अपि पशुपाः बहुमतियुतास्तेऽपि पशुपा द्विजेन्द्रान् अर्चन्तो बलिम् अददुः उच्चैः बलिमददुरुच्चैः क्षितिभृदे व्यदुः प्रादक्षिण्यं सुभृशम् अनमन् आधरयुताः सुभृशमनमन् आधरयुताः त्वम् आदः शैलात्मा त्वमादशैलात्मा बलिम् अखिलम् आभीरपुरतः बलिमखिलमाभीरपुरतः भवद्वाजं श्रुत्वा बहुमतियुतास्तेऽपि पशुपा द्विजेन्द्रानर्चन्तो बलिमददरुच्चैक्षितिभृदे व्यदुप्रादक्षिण्यं सुभृशमनमन्नाधरयुता स्वामादशैलात्मा बलिमखिलमाभीरपुरतः अवोजः च एवम् अवोजश्चैवं तान् किमिह विदधं मे निगदितं गिरीन्द्रः ननु एष गिरीन्द्रो नन्वेष स्वबलिम् उपभुङ्क्ते स्ववपुषा अयं गोत्रः गोत्रद्विषि च कुपिते रक्षितुम् अलं समस्तानि इति उक्ता समस्तानित्युक्ता जहृषुरगिला गोकुलजुषा अवोजश्चैवं तान् किमिह विदधं मे निगदितं गिरीन्द्रो नन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषिज कुपिते रक्षितुमलं समस्तानीत्युक्ता जहृषुरगिला गोकुलजुषा परिप्रीधा याताः गलो भवद् उपेताः व्रजजुषः भवदुपेता व्रजजुषो व्रजं यावद् तावद् निजमग विभङ्गं यावत् तावत् निजमग विभङ्गं निशमयन् भवन्तं जानन् अपि
अधिकरजसा आक्रान्तहृदयः जानन्नपि अधिकरजसा आक्रान्तहृदयः न सेहे देवेन्द्रः त्वद् उभरचित आत्म उन्नतिः अपि देवेन्द्रस्त्वदुपरचिदात्मोन्नतिरपि परिप्रीतायादा खलु भवदुपेता व्रजजुषो व्रजं यावत् तावत् निजमगविभङ्गं निशमयन् भवन्तं जानन्नपि अधिकरजसा आक्रान्तहृदयो न सेहे देवेन्द्र स्तोदुपरचिदात्मोन्नतिरपि मनुष्यत्वं यादः मधुभिदपि देवेषु अविनयं विदत्ते चेद् नष्टः त्रिदशसदसां विदत्ते चेन्नष्टः त्रिदशसदसां को अपि महिमा ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तः त्वं जेतुं सह किल मघवा दुर्मदनिधिः मनुष्यत्वं याधो मधुभिदपि देवेष्वविनयं विदत्ते चेत् नष्ट त्रिदशसदसां कोऽपि महिमा ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं स किल मघवा दुर्मदनिधे त्वदावासं हन्तुं प्रलयजलधान् अम्बरभुवि प्रहिण्वन् बिभ्राणः कुलिशम् अयम् कुलिशमयमभ्रेभगमनः प्रदस्थे अन्यैः अन्तः दहन मरुदाद्यैः विहसितः प्रदस्ते अन्यै अन्तर्दहनमरुदाद्यैर्विहसितः भवन्माया नैव त्रिभुवनपते मोहयदिकम् त्वदावासं हन्तुं प्रलयजलदानम्भरभुवि प्रहिण्वन् बिभ्राण कुलिशमयमभ्रेभगमना प्रदस्ते अन्यै अन्तर्दहनमरुदाद्यैर्विहसितो भवन्माया नैव त्रिभुवनपदे मोहयदिकम् सुरेन्द्रः क्रुद्धश्चेद् द्विजकरुणया शैलकृपयापि अनादङ्गः अस्माकं नियतः इति विश्वास्य पशुपान् अहो किं न आयाधो
अहो किं न आयातः गिरिबिद् इति सञ्चिन्त्य निवसन् अहो किन् आयातो गिरिबिद् इति सञ्चिन्त्य निवसन् मरुद्गेह आदीश प्रणुद मुरवैरिन् मम गदान् मरुद्गेहादीश प्रणुद मुरवैरिन् मम गदान् सुरेन्द्र क्रुद्धञ्चेद द्विजकरुणया शैलकृपयापि अनादङ्गो अस्माकं नियत इति विश्वास्य पशुपान् अहो किं नायातो गिरिबिद् इति सञ्चिन्त्य निवसन् मरुद्गेहादीश प्रणुद मुरवैरिन् मम गदान्।